नमो नमः। अत्र भवतां सर्वेषामपि स्वागतम्। अद्य वयं शिलालेखविषये पठिष्यामः। शिलालेखः कीदृशः भवति, शिलालेखस्य किं प्रयोजनम् आसीत्, शिलालेखस्य किं महत्त्वं भवति इत्यादिकान् सर्वान् विषयान् गृहीत्वा वयमद्य अत्र पठिष्यामः। शिलालेखः अत्र अस्माकं प्रथमः पाठः। शिलालेखसम्बन्धी ये विषयाः सन्ति येषाम् अद्य वयं विचारं करिष्यामः ते सन्ति पठनीयविषयाः। शिलालेखस्य परिभाषा, शिलालेखस्य प्रयोजनं, शिलालेखस्य महत्त्वं, शिलालेखस्य स्थानं, गिरनाराभिलेखस्य ऐतिहासिकपरिचयः, गिरनाराभिलेखस्य सविस्तरं परिचयः, अनेन अभिलेखेन प्राप्तानि ऐतिहासिकतथ्यानि। शिला नाम भवति प्रस्तरः। प्रस्तरः यथा हिन्दीभाषायाम् उच्यते पत्थर इति। लेखः भवति विन्यासः, यस्मिन् लिख्यते, येन वा लिख्यते इति लेखः। शिलालेखः अर्थात् प्रस्तरे यः अपि लिख्यते तस्य नाम भवति शिलालेखः। प्राचीने काले किम् आसीत्, यथा वयमद्य द्रक्ष्यामः सैन् बोर्ड् भवति अथवा ध्वनिविस्तारकयन्त्रं भवति, तेन ध्वनिविस्तारकयन्त्रेण कश्चिदपि आदेशः भवति सर्वकारस्य, सः सर्वस्मै श्राव्यते। यथा कश्चित् ग्रामे भवति, तस्य पार्श्वे किमपि श्रवणस्य कृते यन्त्रं न भवति, तदर्थम् अद्यापि अस्मिन्नपि युगे ध्वनिविस्तारकयन्त्रेण याने याने ये सर्वकारीयजनाः सन्ति ते परिभ्रमन्ति, जनान् उद्बोधयन्ति यत् सर्वकारस्य कः आदेशः। तथैव प्राचीने काले किम् आसीत्, यत् अस्य कार्यस्य कृते शिलालेखस्य ग्रहणं कृत्वा जनान् नृपः उद्बोधयन्ति स्म, अतएव अस्य नाम शिलालेखः भवति। अस्य तस्मिन् काले बहु प्रयोजनम् आसीत्। शिलालेखस्य का परिभाषा इत्यस्मिन् विषये अत्र उच्यते अस्माभिः यत् शिला नाम प्रस्तरस्य भवति। प्रस्तर नाम पत्थर इति हिन्दीभाषायाम् उच्यते। लेखशब्दस्य अर्थः लेखनं। शिलायां यः लेखनं क्रियते स भवति शिलालेखः। अर्थान्तरे प्राचीने काले प्रजार्थं सन्देशाय यः अक्षरविन्यासः शिलायां क्रियते स्म स शिलालेखः। अद्य यदापि यत्रापि ये प्राचीना ऐतिह्यविदः सन्ति ते यत्र कुत्रापि गत्वा यत्र अस्माकम् ऐतिहासिकभूमिः वर्तते तत्र गत्वा भूमिं खनित्वा एतादृशा ये शिलालेखाः सन्ति तान् अन्वेषयन्ति। तान् अन्विष्य च तत्र किं किं लिखितमस्ति, कस्य कस्य नृपस्य विषये तत्र लिखितमस्ति इत्यादिकं सर्वं विचार्य ते ऐतिह्यम् अस्माकं समक्षे आनयन्ति। शिलालेखस्य कारणात् एव बहूनां राजानाम् इतिहासः अस्माकं समक्षम् आगच्छति। यदि तेषां नृपाणां शिलालेखाः न स्युः चेत् अद्यापि तेषां नृपाणां विषये वयं किमपि ज्ञातुं न शक्नुमः। अतः शिलालेखः एव एकः एतादृशः उपायः यस्मिन् विषये वयं विचार्य तत्र वयम् एवं ज्ञातुं शक्नुमः यत् एषः कस्य नृपस्य विषये ऐतिहासिकतथ्यम् उद्घाटयति। तथैव अग्रे उच्यते शिलालेखस्य प्रयोजनं। शिलालेखस्य किं प्रयोजनं? शिलालेखं प्रजाभ्यः सन्देशप्रदानार्थं नृपो लेखयति स्म। यथा अद्यापि ध्वनिविस्तारकयन्त्रमाध्यमेन याने स्थित्वा सर्वकारीयजनाः ग्रामं ग्रामं प्रति गत्वा जनान् उद्बोधयन्ति, जनान् च प्रेरयन्ति भवन्तः किं कुर्वन्तु इत्यादिकं। तथैव शिलालेखः अपि जनान् उद्बोधयति स्म तस्मिन् काले। यतोहि नृपस्य समक्षम् एतादृशः अयमेव एकः उपायः आसीत् येन माध्यमेन वयं जनान् उद्बोधयितुं शक्नुमः वा उद्बुद्धः भवितुं शक्नुमः। प्राचीने काले नृपः सन्देशानां राजाज्ञानां च प्रसाराय शिलालेखस्य उपयोगं कुर्वन्ति स्म। यतोहि यथा अद्य दूरवाणी विद्यते अथवा ईमेल् माध्यमः वर्तते अथवा अन्यच्च पत्रम् एकं समीचीनं माध्यमं वर्तते, तेन माध्यमेन झटिति एव जनाः जानन्ति। अथवा दूरदर्शन यन्त्रं भवति, तस्मिन् यन्त्रे एकस्मिन् क्षणे एव अस्माकं समाजे किं घटति, किं च प्रचलति, किं परिवर्तते,
कुत्रापि विदेशेपि किं भवति, एकेनैव निमेषेण वयं झटितुं जातुं शक्नुमः। परन्तु तस्मिन् प्राचीने काले एतादृशः कश्चिदपि उपायः अस्माकं पार्श्वे अथवा नृपाणां पार्श्वे न आसीत्, येन माध्यमेन ते प्रजाः उद्बोधयितुं झटिति शक्नुवन्ति। अतः तेषां पार्श्वे अयमेव शिलालेखः एक एतादृशः उपायः आसीत्, येन उपायेन ते झटिति जनान् उद्बोधयितुं समर्थाः भवन्ति स्म। अत एव अत्र उच्यते प्राचीने काले नृपः सन्देशानां राजाज्ञानां च प्रसाराय शिलालेखस्य उपयोगं कुर्वन्ति स्म। यदा कदा नृपः प्रजां सम्बोधयितुमपि शिलालेखस्य उपयोगं कुर्वन्ति स्म, यथा प्रजाः धर्मे रताः स्युः, प्रजाः सत्यं वदेयुः, प्रजाः धार्मिककार्याणि कुर्वन्तु, प्रजाः परस्परम् ईर्ष्यां मा कुर्वन्तु इत्यादिकं यदपि धार्मिकः उपदेशः वर्तते, तस्य उपदेशस्य कृते अपि यदा कदा नृपः शिलालेखस्य उपयोगं कुर्वन्ति स्म। शिलालेखं पठित्वा प्रजा नृपस्य आशयेन परिचिता भवति स्म। नृपः अस्माकं कृते किं करोति, नृपः अस्मान् किम् उपदिशति, नृपः सम्प्रति अस्माकं हिताय किं करिष्यति इत्यादिकं सर्वमपि नृपः शिलालेखमाध्यमेनैव विज्ञापयति स्म। शिलालेखस्य किं महत्त्वं विद्यते इत्यस्मिन् विषये अत्र उच्यते, शिलालेखः बहुकालं यावत् सुरक्षितो भवति। यथा कर्गदः कागज इति वर्तते, यदि तस्य उपरि जलं पतति चेत् स क्षणे एव तस्य विनाशः भवितुं शक्नोति। परन्तु शिलालेखः एक एतादृशः उपायः वर्तते, वर्षा वा स्यात्, वृष्टिः स्यात्, झञ्झावातः स्यात् वा तस्य उपरि जलप्रपातः स्यात्, जलस्य निपातनं तत्र स्यात्, परन्तु तस्य शिलालेखस्य किमपि न भवति। अत एव उच्यते शिलालेखः बहुकालं यावत् सुरक्षितो भवति। शिलालेखे लिखितः सन्देशोऽपि जनान् दीर्घकालाय सम्बोधयति। अतः यथा एकस्मिन् स्थाने शिलालेखः अस्माभिः स्थापितः, तं शिलालेखं दृष्ट्वा अनेके जनाः बहुकालं यावत् सम्बोधिताः भवन्ति। तस्मिन् शिलालेखे किं लिखितम् अस्ति, तं लिखितं दृष्ट्वा ते उद्बुद्धाः भवन्ति, उद्बोधिताः भवन्ति। तं शिलालेखं दृष्ट्वा नृपः अस्माकं कृते किं कथयति इति विचार्यते, तथैव व्यवहरन्ति। अतिवृष्टौ, अत्यातपे, झञ्झावाते इत्यादि विपत्सु अपि शिलालेखः कमपि विकारं न प्राप्नोति, तस्य किमपि न भवति। स यथा स्थापितः तथैव अस्माकं समक्षे बहुकालं यावत् तिष्ठति। अन्येन कर्गदादिमाध्यमेन तु सः सन्देशः झटिति विनश्यति, तस्य विनाशः भवति। तथा सर्वेषां प्रजाजनानां कृते सुलभोऽपि नास्ति। यथा यदि वयम् अद्यापि द्रक्ष्यामः चेत्, यथा ईमेल् एकः माध्यमः अस्ति सम्प्रेषणस्य, परन्तु ईमेल् माध्यमेन अपि सर्वे जनाः अद्यापि अस्मिन् युगे अपि उद्बोधिताः भवितुं न शक्नुवन्ति। यथा वीडियो माध्यमेन अपि जनाः उद्बोधिताः भवन्ति, परन्तु एक एव वर्गः य अर्थेन अथवा य आधुनिकी सम्प्रेषण प्रणाली वर्तते, तया प्रणाल्याः यः परिचितः वर्तते, स एव जनः तेन लाभं कर्तुं शक्नोति। परन्तु ये जनाः ग्राम्याः सन्ति, ग्रामे निवसन्ति, वा ये जनाः अपठिताः सन्ति, ते जनाः तेन माध्यमेन उद्बोधिताः भवितुं न शक्नुवन्ति। तेषां कृते अद्यापि यथा शिलालेखः वर्तते अथवा कश्चित् एतादृशः लेखः यः बहुकालं यावत् तिष्ठति, सः लेखः उपादेययुक्तः भवति। अत एव अत्र उच्यते अन्येन कर्गदादिमाध्यमेन तु सः सन्देशः झटिति विनशति, तथा सर्वेषां प्रजाजनानां कृते सुलभोऽपि नास्ति। अत एव शिलालेखः उपादेययुतः। यथा अद्यत्वे ध्वनिविस्तारकयन्त्रद्वारा सर्वकारीय आदेशः ग्रामे ग्रामे, नगरे नगरे सर्वकारीयजनैः प्रदीयते, तथैव प्राचीने काले शिलालेखोऽपि एतत् कार्यं सम्पादयति स्म। अत एव शिलालेखस्य तस्मिन् काले बहु महत्त्वम् आसीत्। शिलालेखस्य किं स्थानं, शिलालेखः कस्मिन् कीदृशे वा स्थाने प्रयुज्यते स्म अथवा आयुज्यते स्म, शिलालेखस्य किं स्थानमासीत् इत्यस्मिन् विषये मया उच्यते यत् शिलालेखः एतादृशे सार्वजनिके स्थले भवति यत्र प्रजाजनानाम् आवागमनं बहु भवति। अर्थात् तादृशे स्थाने शिलालेखस्य महत्त्वम् अधिकं भवति स्म, यत्र जनाः बहवः आगच्छन्ति स्म। यथा अद्यापि यदि वयम् अस्मिन्
आधुनिके युगे वदिष्यामि यथा बस् स्थानकं भवति, रेल् स्थानकं भवति, यत्र वा जनाः बहवः जनसम्मर्दः वा यत्र भवति तत्र आगत्य जनाः एकत्रिताः भवन्ति, तत्र यत् लिखितमस्ति तं पठित्वा जनाः उद्बोधिताः भवन्ति। तथैव शिलालेखः अपि एतादृशे सार्वजनिके स्थले भवति स्म, यत्र प्रजाजनानाम् आवागमनं बहु भवति, यत्र सरलतया जनाः इमं शिलालेखं द्रष्टुं शक्नुयुः। यथा अद्यापि अस्मिन्नपि काले यदा कश्चित् जनता कृते यदि वयं विचारं कुर्मः यत् एषः अस्माकं विचारः जनता समक्षं गच्छेत्, तर्हि वयं किं कुर्मः यत् यत्र जनाः बहवः आगच्छन्ति वा य कश्चिदपि मार्गस्य चतुष्पथः भवति, तत्र तस्मिन् चतुष्पथे वयं किं कुर्मः यत् एकं फ्लेक्स् इति कृत्वा तत्र स्थापयामः। तस्मिन् फ्लेक्स् मध्ये किं किं लिखितमस्ति, येपि जनाः ततः गच्छन्ति वा आयन्ति ते सर्वेपि तत्र पश्यन्ति। तथैव तस्मिन्नपि काले यत्र जनाः बहु आगच्छन्ति स्म, तत्रैव अयं शिलालेखः स्थाप्यते स्म। यथा अद्यत्वे सङ्गणकयन्त्रनिर्मितं बैनर् पत्रं प्रयुज्यते, तथैव प्राचीने काले शिलालेखः तदेव कार्यं करोति स्म। सम्प्रति सर्वप्रथमं वयमत्र शकराजस्य रुद्रदामनः गिरनार अभिलेखविषये चर्चां कुर्मः। अस्माकं यः पठनीयविषयः वर्तते तस्मिन् सर्वप्रथमः अस्माकं शिलालेख सम्बन्धी यः विषयः वर्तते तत्र शकराजस्य रुद्रदामनः यः गिरनाराभिलेखः, तस्य अभिलेखस्य विषये वयं चर्चां कुर्मः। अयम् अभिलेखः बहु प्रसिद्धः अस्ति, इतिहासे अस्य बहु वैशिष्ट्यं वर्तते। तत्रापि प्रथमं वयम् अस्य गिरनाराभिलेखस्य ऐतिहासिकपरिचयं प्राप्नुमः। ऐतिहासिकपरिचयेन वयम् एवं ज्ञास्यामः यत् अस्य कीदृशम् ऐतिहासिकमहत्त्वम् आसीत्। गिरनाराभिलेखस्य ऐतिहासिकपरिचयम् उद्धर्तुं वयम् अत्र वक्तुं शक्नुमः यत् अस्य शिलालेखस्य स्थानं जूनागढ़ नगरम् आसीत्। एतद् नगरं गुजरात् प्रान्ते सम्प्रति वर्तते। अस्य शिलालेखस्य भाषा संस्कृतं वर्तते। अस्य शिलालेखस्य या लिपिः वर्तते सा लिपि ब्राह्मी वर्तते। अस्य शिलालेखस्य कालः रुद्रदाम्नः नृपस्य राज्यकालः। तस्मिन् राज्यकाले 72तमं शक संवत् वर्तते, यतोहि अयं रुद्रदामः नृपः अनेन नृपेण स्वस्य एकः संवत् प्रचालितः, तस्य संवतः नाम शक संवत् इति वर्तते। विषयः रुद्रदाम्नः प्रान्तीयशासकेन सुविशाखेन सुदर्शन सेतुबन्धस्य पुनर्निर्माणं कारितम्। अस्य जूनागढ़ अभिलेखस्य मुख्यं यत् प्रयोजनं वर्तते तत् प्रयोजनमस्ति यत् अस्य रुद्रदाम्नः एकः प्रान्तीयशासकः आसीत्। यथा अद्यापि भारते एकः केन्द्रीयसर्वकारः वर्तते, तथा च राज्ये एकः राज्यसर्वकारः वर्तते, तथैव तस्मिन् काले रुद्रदामन् सदृशः यः नृपः स केन्द्रीयसर्वकार सदृशः, तथा च यः सुविशाखः वर्तते यः स मुख्यमन्त्री सदृशः यः प्रान्ते भवति। तेन सुविशाखेन सुदर्शन नामकम् एकं तडाग सदृशं वर्तते, तस्मिन् सेतुबन्धस्य पुनर्निर्माणं तेन सुविशाखेन कारितम्। अस्मिन् अभिलेखे सेतुबन्धस्य प्राक्तन इतिहासः तत्र उक्तः वर्तते यत् रुद्रदाम्नः प्रागपि तत्र केन केन नृपेण किं किं कार्यं कारितम्। रुद्रदाम्नः राजनैतिकोपलब्धयश्च तत्र उत्कीर्णाः सन्ति अस्मिन् अभिलेखे। अस्य अभिलेखस्य इतिहासे बहु महत्त्वम् अस्ति, यतोहि अयम् अभिलेखः बहुभिः नृपैः सम्बद्धः वर्तते। गिरनाराभिलेखस्य सविस्तरं परिचयः अत्र अस्माभिः उच्यते। अयम् अभिलेखः गुजरात् प्रान्तस्य जूनागढ़ नगरस्य गिरनार नामक पर्वतस्य प्रदेशे विद्यते। गिरनार नामक पर्वते स्थित्वात् अस्य अभिलेखस्य नाम गिरनाराभिलेखः सञ्जातः, यतोहि तस्य पर्वतस्य अपि नाम गिरनार पर्वतः, अतः एव तस्य अभिलेखस्य यः अभिलेखः तस्मिन् पर्वते प्राप्यते तस्मात् कारणादेव अस्य अभिलेखस्य नाम गिरनाराभिलेखः सञ्जातः। अयम् अभिलेखः शुद्ध संस्कृतभाषायाम् उपलभ्यते। अशोकस्य स्कन्दगुप्तस्य चापि अभिलेखो अत्र पर्वते अंकितो विद्यते, अत एव निश्चितमेव तत् महत्वपूर्णं स्थानम् आसीत् इति। यतोहि अत्र अनेन शिलालेखेन गिरनार अभिलेखेन च अशोकः अपि सम्बद्धः,
स्कन्दगुप्तः अपि सम्बद्धः, तथा च रुद्रदामन् नामकः नृपः अपि सम्बद्धः। एतस्मात् कारणात् निश्चितमेव इदं विद्यते यत् एतत् स्थलं महत्त्वपूर्णम् आसीत्। अस्य स्थलस्य महत्त्वपूर्णकारणादेव अत्र अस्य सुदर्शननामकस्य तडागस्य पुनर्निर्माणम् अनेन रुद्रदाम्ना नृपेण कारितम्। अग्रे गिरिनाराभिलेखस्य सविस्तरं परिचय इत्यस्मिन् विषये अग्रे उच्यते। रुद्रदामन् नामकस्य नृपस्य नैके अभिलेखाः, परं च अयम् एकाकी अभिलेखः यो हि तस्य नृपस्य विषये व्यवस्थितं ज्ञानं प्रददाति। अन्येपि अभिलेखाः अस्य रुद्रदामनृपस्य सन्ति, परन्तु तैः अभिलेखैः अस्य नृपस्य विषये स्पष्टपरिचयः न प्राप्यते, परन्तु अनेन शिलालेखेन स्पष्टः परिचयः प्राप्यते। अनेन अभिलेखेन विज्ञायते यदयं क्षत्रपः आसीत्, अर्थात् तत्र तस्मिन् समये बहवः लघु नृपाः आसन्, परन्तु तेषामपि लघुनृपाणाम् अयम् एकः नृपः आसीत् यः क्षत्रपः उच्यते। क्षत्रपः शक्सम्बद्धः, अर्थात् शक्सम्बद्धः ये लघु नृपाः आसन् ते क्षत्रनाम्नः प्रसिद्धाः। तेषां सर्वेषामपि क्षत्राणां पाता पालयिता वा क्षत्रपः अयं रुद्रदामन् नामकः नृपः उच्यते। अनेकेषां क्षत्रपाणां शासकत्वाद् अयं महाक्षत्रपः आसीत्। क्षत्रपः ये लघु स्थानस्य नृपाः सन्ति तेषां सर्वेषां नृपाणाम् अयं शासकः, अत एव अयं महाक्षत्रपः आसीत्। अयम् उज्जैननगरस्य क्षत्रपकुलस्य प्रमुखः शासकः आसीत्। उज्जैनी मध्यप्रदेशप्रान्ते वर्तते। सम्प्रति उज्जैन इति नाम्ना प्रसिद्धं नगरं वर्तते। तस्यैव नगरस्य क्षत्रपकुलस्य अयं शासकः प्रमुखः आसीत्। अस्मिन् अग्रे गिरिनाराभिलेखस्य सविस्तरपरिचये उच्यते। अस्य अभिलेखस्य नायकः रुद्रदामन् नाम नृपो विद्यते। महाक्षत्रप इति उपाधिना समलङ्कृतोऽयम्। अस्मिन् अभिलेखे अस्य नृपस्य वंशः, कृतित्वं, व्यक्तित्वं, सुदर्शननामकस्रोतो विषयश्च उल्लिख्यते। अर्थात् अयं रुद्रदामन् नाम नृपः वर्तते। अस्य किं कृतित्वं, कीदृशं व्यक्तित्वं, किं च करोति स्म, अस्य स्वभावः कीदृशः आसीत्, कीदृशी अस्य प्रकृतिः, किं च करोति स्म, प्रजाजनानां कृते अयं कीदृशः आसीत् इत्यादिकं सर्वमपि विषयम् अत्र शिलालेखे उपलभ्यते। अत एव अनेन तदानीन्तनम् ऐतिह्यमपि आलोक्यते यत् तदा कीदृशम् ऐतिह्यम् आसीत्, अथवा रुद्रदामन् नृपस्य यः परिचयः अस्ति सः कीदृशः वर्तते, तस्य स्वभावः कीदृशम् आसीत् इत्यादिकं सर्वमपि वयं शिलालेखमाध्यमेन विज्ञातुं शक्नुमः। अनेन अभिलेखेन प्राप्तानि ऐतिहासिकतथ्यानि सन्ति। यथा रुद्रदामन् विषये रुद्रदाम्नः वंशपरिचयः अत्र प्रस्तूयते। अर्थात् शिलालेखे रुद्रदामन् नृपस्य वंशः कीदृशः आसीत् तस्य परिचयः अत्र विस्तरेण प्रस्तूयते। यदयं ख्यातिप्राप्तस्य महाक्षत्रपस्वामी चेष्टनस्य पौत्रः, अर्थात् अस्य यः पितामहः आसीत् तस्य नाम चेष्टनः आसीत्। तथा च नृपस्य महाक्षत्रपस्वामिनः जयदाम्नः पुत्रः, अर्थात् अस्य यः पिता आसीत् तस्य नाम जयदामा आसीत्। चेष्टनाय रुद्रदाम्ने च महाक्षत्रपदस्य प्रयोगः राजनीतिकदृष्ट्या तयोः महता स्वतन्त्रसत्ताद्योतकश्च विद्यते। चेष्टनः रुद्रदाम्नः अयं पितामहः वर्तते। अस्य कृते महाक्षत्रप इति पदस्य प्रयोगः वर्तते। अस्माभिः पूर्वमेव उक्तं यत् महाक्षत्रपः सः भवति यत् यः क्षत्रपाणाम् उपरि राज्यं करोति। अयमपि अस्य यः पितामहः आसीत् सः अपि तादृश एव महानायकः आसीत् इति शिलालेखेन सिद्ध्यति। तथा च रुद्रदाम्नः यः पिता वर्तते जयदामा, सः अपि एकः महानायकः आसीत् इति शिलालेखेन विज्ञायते। रुद्रदाम्नः पिता जयदामन् नाम, तेन सातवाहन वंशस्य नृपे विजयं प्राप्य महाक्षत्रपोपाधिः स्वीकृतः। अर्थात् महाक्षत्रपोपाधिः जयदामन् नाम यः रुद्रदाम्नः पिता वर्तते तेन कदा प्राप्ता इति अस्मिन् विषये उच्यते यत् सातवाहन वंशस्य यः नृपः आसीत् तं नृपं विजित्य अनेन महाक्षत्रपोपाधिः स्वीकृतः। अनेन अभिलेखेन प्राप्तानि ऐतिहासिकतथ्यानि अग्रे सन्ति।
अस्मिन् अभिलेखे रुद्रदाम्नः काल 270तमः निर्दिष्टः। अयं संवत् न कुत्रापि उल्लिखितः, अत एव शकपरिवारेण सह सम्बन्धत्वात् अयं शकसंवत् स्यात् इति अस्माभिः विज्ञायते। अनेन अभिलेखेन प्राप्तानि ऐतिहासिकतथ्यानि यानि सन्ति तेषु अग्रे उच्यते यत् रुद्रदाम्नः विशालं राज्यम् आसीत् यत्र सः शासनं करोति स्म। अनेन अवगम्यते यत् तस्य विशालं विस्तृतं च राज्यमासीत्। अभिलेखे तेन नृपेण स्ववीर्येण जितानि राज्यानि उद्धृतानि सन्ति यत् स्वबलेन स्वपराक्रमेण तेन कानि कानि राज्यानि विजितानि सन्ति तेषां सर्वेषामपि राज्यानाम् अस्मिन् शिलालेखे उदाहरणं प्रदीयते। तद्यथा अनेन अभिलेखेन प्राप्तानि यानि ऐतिहासिकतथ्यानि सन्ति तेषु अत्र उच्यते यत् कुत्र कुत्र तेन शासनं कृतं। शासनानां विषये उच्यते पूर्वापरा करावन्ती, पूर्वस्यां पश्चिमायां च दिशि यः मालवादेशः वर्तते, अवन्तीदेशश्च वर्तते, एतयोः देशयोः उपरि तेन शासनं कृतम्। अनूपनिप्रदः मान्धाताप्रदेशः वर्तते, तत्रापि तेन विजित्य स्वशासनं कारितम्। अनर्थः द्वारिकायाः चतुर्दिक्प्रदेशः वर्तते, सम्प्रति अपि द्वारिका इति प्रसिद्धमेव वर्तते, तत्र तेन विजित्य स्वपराक्रमेण प्रशासनं कृतं। स्वभ्रं साबरमतीनद्याः तटीयभागाः सन्ति, तेषु तटीयभागेषु अपि तस्य शासनम् आसीत् इति शिलालेखेन निश्चितमेव अवगम्यते। अनेन अभिलेखेन प्राप्तानि ऐतिहासिकतथ्यानि यानि सन्ति तेषु अग्रे उच्यते सुराष्ट्रम्। जूनागढ़नगरस्य समीपवर्ती एकः प्रान्तः वर्तते, तत्र अद्यापि सौराष्ट्र इति उच्यते, तस्यैव इदं सुराष्ट्रम् इति नाम वर्तते। तस्मिन् सुराष्ट्रनामके स्थलेपि तेन स्वशासनं कृतं। मरुः मारवाड़ स्थानं वर्तते, मरु इति मरुस्थलमपि उच्यते। इदं स्थानं सम्प्रति राजस्थानप्रदेशे वर्तते, तत्रापि तस्य शासनम् आसीत् इति शिलालेखेन अवगम्यते। कच्छः, कच्छस्थलस्य पार्श्ववर्ती भागः वर्तते, तत्रापि अस्य नृपस्य शासनम् आसीत्। सिन्धः, सिन्धुनद्याः भागः वर्तते, सौवीरः, सिन्धुनद्याः समाप्तिभागः वर्तते। एतयोः स्थलयोः मध्ये अपि अस्य नृपस्य शासनम् आसीत् इति कृत्वा वयम् अत्र द्रष्टुं शक्नुमः यत् अस्य नृपस्य रुद्रदामन् नामकस्य कीदृशं विशालं राज्यमासीत्। अनेन राज्येन अन्येपि केचन प्रदेशाः सन्ति, येषु प्रदेशेषु शासनं कृतं। तेषु कुकुरः इति एकं स्थानं विद्यते। सिन्धुनद्याः वारिपामपर्वतस्य अधोभागः यः विद्यते तत्र इदं स्थानमस्ति। अपरान्तं कोङ्कणभागः वर्तते। निषादः सरस्वतीनद्याः पश्चिमविन्ध्यप्रदेशस्य भागः वर्तते। अन्येपि केचन भागाः तत्र शिलालेखे उद्धृताः सन्ति, परन्तु ये मुख्याः आसन् ते सर्वेपि प्रदेशाः अस्माभिः अत्र उक्ताः। एतेषु प्रदेशेषु एव तेन नृपेण स्वशासनं कृतम्। अग्रे उच्यते रुद्रदामन् नामायं नृपः सातवाहन शासनस्य नृपं द्विवारं पराजितवान्। सातवाहन शासनस्य यः नृपः आसीत् तं द्विवारम् अयं नृपः पराजितवान्। अयम् अस्यैव दुहितुः पतिरासीत् इति ऐतिहासिकाः वदन्ति। ऐतिहासिकाः कथयन्ति यत् सातवाहन शासनस्य यः नृपः आसीत् तस्य नृपस्य एव या पुत्री, तया पुत्र्या सह एव अनेन स्वविवाहः कृतः इति ऐतिहासिकाः वदन्ति। अनेन अभिलेखेन कानि तथ्यानि सन्ति ऐतिहासिकानि यानि प्राप्तानि इति विश्लेष्य अत्र उच्यते अस्मिन् पर्वते यावतामपि शासकानाम् अभिलेखाः प्राप्ताः ते सर्वे येन केन प्रकारेणापि सुदर्शनजलस्रोतसा सह सम्बन्धिताः सन्ति। अत्र शिलालेखे केषाञ्चित् नृपाणां नामानि तत्र उल्लिखितानि सन्ति। तेषां नृपाणां नामोल्लेखः स्य तत्र किं प्रयोजनं वर्तते इत्यस्मिन् विषये अत्र उच्यते यत् तेषां नृपाणां किमपि एकम् एतादृशं तत्र सम्बन्धः आसीत् तेन सुदर्शनजलस्रोतसा, तस्मात् कारणात् एव तेषां तत्र नामानि सन्ति। अशोकस्य जूनागढ़नगरस्य अभिलेखे, स्कन्दगुप्तस्य जूनागढ़नगरस्य अभिलेखे, रुद्रदाम्नः शिलालेखे च अस्य स्रोतसः चर्चा विद्यते। अशोकस्य जूनागढ़नगरे अभिलेखे अपि
अस्य स्रोतस्य नाम वर्तते। स्कन्दगुप्तस्य यः अभिलेखः वर्तते तस्मिन्नपि अस्य नाम स्रोतसः नाम विद्यते। अत्र रुद्रदाम्नः यः शिलालेखः वर्तते जूनागढ़ नगरस्थः तस्मिन्नपि अस्य स्रोतसः सुदर्शननामकस्य नाम वर्तते। परन्तु अत्र इदं ध्यातव्यं यत् अशोकस्य यः जूनागढ़नगरस्य अभिलेखः, स्कन्दगुप्तस्य जूनागढ़नगरस्य यः अभिलेखः अथवा रुद्रदाम्ना यः शिलालेखः वर्तते, एतेषां त्रयाणामपि नृपाणां यः अभिलेखः वर्तते स एकत्रैव एकस्यामेव शिलायां वर्तते इति अस्माभिः ध्यातव्यमेव। अस्य कारणम् इदं स्यात् यत् अत्रत्यानां जनानां जीवने अस्य स्रोतसः महत्त्वम् अत्यधिकम् आसीत्। वयं जानीमः यत् जलं जीवनम् उच्यते। अद्य संस्कृते जलस्य एकं पर्यायपदं वर्तते जीवनं। जीवनं नाम जलस्य वर्तते। तो जलस्य महत्त्वं सर्वेषामपि जनानां समक्षम् आयाति एव। अस्मिन् युगे अपि जलस्य कृते जनाः इतस्ततः परिभ्रमन्ति, परन्तु शुद्धं जलं न प्राप्यते। तो स्यात् तस्मिन्नपि काले यत् जनाः जलस्य कृते अस्य स्रोतसः पार्श्वे आगच्छेयुः, अत्र आगत्य च जलं प्राप्य ते तृप्तिं गच्छन्ति स्म। तस्मात् कारणात् यस्यापि नृपस्य तत्र शासनम् अभवत्, तेन नृपेण अत्र ध्यानं प्रदत्तं यत् अस्य सुदर्शननामकस्य तडागस्य पुनर्निर्माणम् अथवा अस्य संरक्षणस्य उपायः तेन नृपेण कृतः। प्राकृतिकापदां कारणात् अस्य स्रोतसः स्थितिः अतिविकृतिं गतः। प्राकृतिक आपदः भवन्ति, यथा अतिवृष्टिः सञ्जाता, अनावृष्टिः सञ्जाता अथवा झञ्झावातः बहुविधः आगच्छेत्, अथवा कदाचित् एतादृशम् अधिकं जलं पर्वतात् आगच्छति, येन जलेन अस्य सुदर्शनस्य यदपि आसीत् तत्सर्वं विनष्टम्। अस्य यानि कुलानि आसन् तानि सर्वाणि भ्रष्टानि। अस्य तटे ये वृक्षाः आसन् ते सर्वेपि वृक्षाः विनष्टा। एवं कृत्वा सुदर्शनं दुर्दर्शनं जातम्, अर्थात् कश्चिदपि जनः इदं सुदर्शनं द्रष्टुं न वाञ्छति स्म। तो प्राकृतिकानाम् आपदानां कारणात् अस्य स्रोतसः स्थितिः अतिविकृतिं गता। अत एव येनापि शासकेन अत्र राज्यं कृतं तस्यैव ध्यानम् अत्र आगतं, पुनर्निर्माणं च कार्यतं। यतोहि इदं सुदर्शनम् अत्रत्याः ये जनाः आसन् तेषां जनानां जीवने अतीव महत्त्वं स्थापयति स्म। सर्वे जनाः अनेन सुदर्शननामकेन तडागेन सम्बद्धाः आसन्। अत्र आगत्य जलं नीत्वा ते स्वजीवनं धन्यं कुर्वन्ति स्म। अत एव अस्य अत्यधिकं महत्त्वम् आसीत्। यस्यापि नृपस्य अत्र शासनम् अभवत्, तेन नृपेण प्रथमतया अस्य पुनर्निर्माणम् अथवा पुनरुद्धारः च कारितः। अग्रे उच्यते गिरनाराभिलेखेन विज्ञायते यत् सुदर्शनम् इदं दुर्दर्शनं जातं। तत्र अभिलेखे अस्य सुदर्शननामकस्य तडागस्य विशेषणं प्रदीयते दूरदर्शनम्, अर्थात् यं वयं द्रष्टुमपि न वाञ्छामः, यस्य दर्शनं कर्तुं न वाञ्छामः, तद् दूरदर्शनं भवति। तथैव इदं सुदर्शनमपि जातम्। एतत् स्रोतः अशोकपित्रा चन्द्रगुप्तमौर्येण निर्मितम्। अभिलेखेन इदं सुस्पष्टं वर्तते यत् इदं सुदर्शननामकं यत् स्रोतः वर्तते तस्य स्रोतसः निर्माणं चन्द्रगुप्तमौर्येण कारितम्। अस्य संरक्षणकार्यं तेन स्वमन्त्रिणे पुष्यगुप्ताय समर्पितम्, अर्थात् अस्य स्रोतसः पुनर्निर्माणं पुष्यगुप्तः आसीत् अस्य अशोकस्य एकः मन्त्री। तेन मन्त्रिणा अस्य स्रोतसः पुनर्निर्माणं कारितम्। अशोकस्य शासनकाले अस्य स्थितिः दयनीया आसीत्, अत एव तेन अस्य पुनर्निर्माणं कारितम्। तेन स्वप्रान्तपति तुसाहस्पोः नियुक्तः अस्य निरीक्षणाय, अर्थात् अस्य सुदर्शनस्य निरीक्षणाय, अस्य संरक्षणाय अशोकेन तुसाहस्पः नियुक्तः। और यह च चन्द्रगुप्तमौर्य आसीत्, तस्य चन्द्रगुप्तमौर्यस्य यः मन्त्रिः पुष्यगुप्तः आसीत्, तेन मन्त्रिणा अस्य निर्माणं कारितम्। अशोकेन च अस्य पुनर्निर्माणं कारितं। तेन स्वप्रान्तपति तुसाहस्पो अत्र नियुक्तः। पुनश्च रुद्रदाम्नः कालः आगतः। अस्य काले अस्य स्थितिः दयनीयतां गता। अत्र प्राकृतिक आपदा कारणात् अस्य स्थितिः अतीव विकृतिं गता।
अर्थात जनानां कृते अत्र किमपि न आसीत्। सुदर्शनं जनानां जीवने किमपि महत्त्वं न स्थापयति स्म। अतः रुद्रदाम्ना विचारितं यत् अस्य सुदर्शननामकस्य स्रोतसः पुनरुद्धारः स्यात्। अस्य पुनरुद्धाराय तेन बहु प्रयासः कृतः। तत्र उच्यते अनेन गिरनाराभिलेखेन विज्ञायते यदयम् अभिलेखः 50 उत्तरैकशततमे ईस्वी संवत्सरे अत्र स्थापितः। यतोहि अयं सुविशाख नामकः शासकः वर्तते, सः 50 उत्तरैकशततमे ईस्वी संवत्सरे अत्र शासनं करोति स्म। अस्य शासनस्य काले एव अस्य सुदर्शन नामकस्य तडागस्य रुद्रदामन नामकेन नृपेण पुनरुद्धारः कारितः, यस्मात् तत्रत्याः ये जनाः आसन् ते जनाः अतीव सन्तुष्टाः अभवन्। इतः परम् अभिलेखे किं किं लिखितमिति वयम् अग्रिमे पाठे पठिष्यामः। पुनरपि अत्र किं किम् अस्माभिः अधीतम् इति वयं विचारयामः। शिलालेखस्य का परिभाषा इति अस्माभिः अत्र चर्चितं। विज्ञातं च यत् शिलालेखः किं भवति, शिलालेखस्य किं प्रयोजनं, शिलालेखः कुत्र स्थाप्यते, कस्मात् कारणात् स्थाप्यते, तस्य किं प्रयोजनं भवति इत्यपि अस्माभिः अत्र पाठे विचर्चितं। शिलालेखस्य किं महत्त्वम् अस्ति, तदा ये प्राचीनाः नृपाः आसन् ते केन कारणेन शिलालेखं स्थापयन्ति स्म इति अस्माभिः अत्र विचर्चितं और विज्ञातं च यत् तस्य किं महत्त्वं भवति। शिलालेखस्य किं स्थानं, शिलालेखः कुत्र आयोज्यते, कुत्र च अस्य स्थापनं भवति स्म इत्यपि अस्माभिः अस्मिन् पाठे पठितं। गिरनाराभिलेखस्य ऐतिहासिकपरिचयः कीदृशः वर्तते, कस्मात् कारणात् अयम् अभिलेखः विख्यातः वर्तते इति अस्माभिः अस्मिन् पाठे पठितं। गिरनाराभिलेखस्य सविस्तरं परिचयः किम् अस्ति, सः परिचयः अपि अस्माभिः अत्र पठितम्। अनेन अभिलेखेन कानि तानि तथ्यानि सन्ति ऐतिहासिकानि यानि प्राप्तानि, तेषां विषये अपि अस्माभिः बहु विचारः अत्र कृतः इति सम्मेल्य अस्मिन् पाठे अस्माभिः येषु विषयेषु चर्चा कृता ते विषयाः मन्ये यत् सम्यक्तया अस्माभिः जानीतः। अग्रेपि ते विषयाः अपि अस्माभिः बहु सम्यक्तया अत्र विज्ञातः। अग्रिमे पाठे वयं किं पठिष्यामः इति अस्मिन् कृत्वा अग्रिमे पाठे अस्य गिरनाराभिलेखस्य यः मूलपाठः वर्तते तस्य मूलपाठस्य वयं विवेचनं करिष्यामः। विज्ञास्यामश्च यत् तत्र यः मूलपाठः लिखितः वर्तते तस्मिन् मूलपाठे या भाषा वर्तते तया भाषया सह विवेचनं कृत्वा वयं ज्ञास्यामः यत्र तत्र या मूलपाठस्य पङ्क्तिः वर्तते तस्यां पङ्क्तौ किं किम् ऐतिहासिकं तथ्यं तत्र उद्घाटितं वर्तते इति वयम् अग्रिमे पाठे ज्ञास्यामः, विचारं च करिष्यामः इति कृत्वा